पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्यप्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्यप्रार्थनं पुनरब्रवीत्। अदूरवर्तिनीं सिद्धिं राजन् विगणयात्मनः उपस्थितेयं कल्याणी नाम्नि कीर्तित एव यत्। वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गाम् विद्यामभ्यसनेनैव प्रसादयितुमर्हसि। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निशीदास्यां पीताम्भसि पिबेरपः। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिं सूनुः सूनृतवाक् स्रष्टुः विससर्जोर्जितश्रियम्। इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम्। तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः आदेशं देशकालज्ञः शिष्यः शासितुरानतः। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिं सूनुः सूनृतवाक् स्रष्टुः विससर्जोर्जितश्रियम्। सत्यामपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पवित्कल्पयामास वन्यामेवास्य संविधाम्। निर्दिष्टां कुलपतिना सपर्णशालाम् अध्यास्य प्रयतपरिग्रहद्वितीयः। तच्छिष्याध्ययननिवेदितावसानां संविष्टः कुशशयने निशां दिनाय इति। पूर्वस्मिन् श्लोके नंदिनी वनात् प्रत्यागता सायंकाल समयः। तत्र गोष्ठं प्रति गमनसमये नंदिन्याः शफैः उत्थिताः धूलयः दिलीपं स्पृष्टाः येन तीर्थजलस्य प्रोक्षणेन या पवित्रता भवति सा एव पवित्रता नंदिन्याः रजःकणानां स्पर्शेन जाता इति वर्णितवान्। इदानीं तामेव नंदिनीं दृष्ट्वा पुनः राजानं कथयति। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्यप्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञः तपोनिधिः याज्यम् आशंसिता वन्ध्यप्रार्थनं पुनः अब्रवीत् इति। तां सा तेताः तां तेताः जानन्ति पुण्यदर्शनां पुण्यं दर्शनं यस्याः सा पुण्यदर्शना इति बहुव्रीहि समासः। दृष्ट्वा इति क्त्वान्तम् अव्ययम्। निमित्तज्ञः अकारान्त पुल्लिङ्गः प्रथमैकवचनं। निमित्तं जानाति इति निमित्तज्ञः। निमित्तम् इत्युक्ते शकुनशास्त्रं शकुनं जानाति इत्यर्थः। तादृशः निमित्तज्ञः उपपदसमासः अस्ति कृदन्तशब्दः। तपोनिधिः तपसां निधिः तपोनिधिः षष्ठी तत्पुरुषसमासः। इकारान्त पुल्लिङ्गः प्रथमैकवचनं।
याज्यम् अकारान्त पुल्लिङ्गः द्वितीय एकवचनम् आशंसितावन्ध्य प्रार्थनम् अकारान्त पुल्लिङ्गः द्वितीय एकवचनम् आशं न वन्ध्यम् अवन्ध्यम् अवन्ध्यं तत् प्रार्थनम् अवन्ध्य प्रार्थनम् अव्यर्थ प्रार्थना इत्यर्थः आशंसिते अवन्ध्य प्रार्थना प्रार्थनम् यस्य सः यस्य दिलीपस्य आशंसिते मनोरथे प्रार्थना अव्यर्था न व्यर्था इत्यर्थः तादृशं नाम सफल मनोरथम् इत्यर्थः तादृशं दिलीपम् इति अत्र बहुव्रीहि समासः पुनः इति पुनर् अव्ययम् अब्रवीत् ब्रूञ् व्यक्तायां वाचि इति धातुः ब्रवीति इति परस्मैपदिनः लङि अब्रवीत् अब्रूताम् अब्रुवन् इति प्रथमपुरुषे एकवचने भवति अन्वयः अत्र समासः जातः इदानीम् अन्वयः एवमस्ति निमित्तज्ञः तपोनिधिः पुण्यदर्शनां तां दृष्ट्वा आशंसितावन्ध्यप्रार्थनं याज्यं पुनः अब्रवीत् निमित्तज्ञः शकुनज्ञः तपोनिधिः तपस्वी वसिष्ठः पुण्यदर्शनां पवित्र दर्शनां पवित्रावलोकनां तां नन्दिनीं दृष्ट्वा अवलोक्य आशंसितावन्ध्यप्रार्थनं सफल मनोरथं याज्यं यज्ञयागादिकं कारयितुं योग्यं दिलीपं पुनः भूयः अब्रवीत् उक्तवान् वसिष्ठः दिलीपं पुनः उक्तवान् वसिष्ठः कीदृशः इत्युक्ते शकुनज्ञः शकुननिमित्तज्ञः इति पदमेव प्रयुङ्क्ते कालिदासः यतोहि यदा सः दिलीपस्य सन्तानावरोधकारणं दृष्टवान् समाधानं कथयितुं चिन्तितवान् तदा एव वनात् नन्दिनी उपस्थिता तर्हि एतादृशं शकुनं दृष्ट्वा यतोहि तस्य अवरोधस्य निवारणहेतुः अथवा निवारणनिदानं नन्दिनी एव वर्तते सा एव स्वयं उपस्थिता इति हेतोः तर्हि दिलीपस्य यः अवरोधः आसीत् सः अवरोधः अपि अवश्यमेव गतः तस्य मनोरथः अवश्यं सेत्स्यति इति अवश्यं सः तत्र काकतालीय न्यायवत् दृष्टवान् अतः निमित्तज्ञः इति पदं प्रयुङ्क्ते कालिदासः एवं तपस्वी वर्तते अत एव सः नन्दिनीं दृष्ट्वा दिलीपस्य दुःखं निवारितं भविष्यति इति तदपि अवलोकितवान् यतोहि पुण्यं दर्शनं यस्याः दर्शनमेव पुण्यं तादृश नन्दिनी इदानीम् उपस्थिता वर्तते अतः तादृशीं नन्दिनीम् अवलोक्य सः चिन्तितवान् दिलीपस्य या प्रार्थना वर्तते यद् निवेदनं वर्तते अवरोधस्य परिहारः कः इति तादृश परिहारोऽपि इदानीं लब्धः येन दिलीपस्य प्रार्थना व्यर्था नास्ति अवश्यं तस्य दिलीपस्य प्रार्थना सफला भविष्यति इति दिलीपस्य मनोरथः अवश्यं सेत्स्यति इति दृष्ट्वा तादृशं याज्यं यज्ञयागादिकं कारयितुं योग्यं राजानं दिलीपं पुनः कथितवान् नाम इदानीं मत्प्रसूतिमनाराध्य इति सुरभेः यः शापः आसीत् तस्य शापस्य एतावता किञ्चित् समाधानं प्राप्तं नाम साक्षात् नन्दिनी एव उपस्थिता
अभवत् अतः आराधनां कर्तुम् अग्रे मनोरथं च सफलीकर्तुम् एकं सोपानम् इदानीं दिलीपस्य प्राप्तमस्ति। अतः दिलीपस्य या प्रार्थना आसीत् सा प्रार्थना व्यर्था नास्ति। अवश्यं सः मनोरथः तस्य मनोरथः सफलः इति विचिन्त्य तादृशं दिलीपं नन्दिनीं दृष्ट्वा सः तपस्वी निमित्तज्ञः शकुनज्ञः मुनिः वसिष्ठः भूयः नाम पुनः उक्तवान्। किम् उक्तवान् इति अग्रिमश्लोके वर्तते। नाम्नि कथिते एव नन्दिन्याः उपस्थितिः जाता। यदा सः नन्दिन्याः सेवां विना सन्तानं न भवति इत्यादिकं वदन् आसीत्, तदा एव सा उपस्थिता अभवत्। तर्हि एतादृशं शुभशकुनं प्राप्तं वर्तते। अतः अवश्यं भवतः मनोरथः सेत्स्यति सिद्ध्यति इति यतोहि नामकथनमात्रेण एव सा उपस्थिता अभवत्। तर्हि भवतः समस्यापि परिहृता इति सूचयति। तदूरवर्तिनीं सिद्धिं राजन्विगणयात्मनः उपस्थितेयं कल्याणी नाम्नि कीर्तित एव यत्। अदूरवर्तिनीं सिद्धिं, अदूरवर्तिनीं ईकारान्त स्त्रीलिङ्ग शब्दः द्वितीयकवचनमस्ति। सिद्धिं इकारान्त स्त्रीलिङ्गः द्वितीयकवचनं। राजन् इति संबोधन प्रथम एकवचनं। हे राजन्। विगणय वि उपसर्गः गणसंख्याने धातुः चुरादिगणे वर्तते। लोट् लकारे मध्यमपुरुषे एकवचने वर्तते। आत्मनः षष्ठे एकवचनं नकारान्त पुल्लिङ्गः। उपस्थिता इयम् आकारान्त स्त्रीलिङ्गः। इयम् इति इदं स्त्रीलिङ्गः सर्वनाम शब्दः प्रथम एकवचनं। कल्याणी ईकारान्त स्त्रीलिङ्गः प्रथम एकवचनं। नाम्नि नामन् इति नकारान्त नपुंसकः सप्तम एकवचनं। कीर्तिते कीर्तिता इति आकारान्त नपुंसकः नाम्नि इत्यस्य विशेषणम्, अतः सप्तम एकवचनं। एव इति अव्ययम्, यद् इति अव्ययमस्ति। अदूरवर्तिनी न दूरे वर्तितुं शीलमस्याः इति अदूरवर्तिनी अत्र उपपदसमासः तद्वृत्तिः वर्तते। विद् अन्यत्र समासः नास्ति, एकत्रैव समासः। इदानीम् अन्वयः एवमस्ति। हे राजन्, आत्मनः सिद्धिम् अदूरवर्तिनीं विगणय यत् इयं कल्याणी नाम्नि कीर्तिते एव उपस्थिता। हे राजन्, हे दिलीप, आत्मनः स्वस्य सिद्धिं साफल्यं नाम मनोरथम् अदूरवर्तिनीं विगणय समीपे विद्यमानं चिन्तय जानीहि। नाम भवतः मनोरथः नातिदूरे वर्तते, नाम अत्यन्तम् अल्पे समये एव भवतः मनोरथः सिद्ध्यति। किमर्थम् इति चेत् यस्मात् कारणात् इयम् एषा कल्याणी मङ्गलमूर्तिः शुभमूर्तिः नन्दिनी नाम्नि कीर्तिते एव उपस्थिता। नामकथनमात्रेण एव उपस्थिता जाता। अभिधाने कथिते एव निश्चयेन सा प्राप्ता वर्तते। यदा नन्दिन्याः सुरभेः पुत्र्याः नामग्रहणं कृतं तदनु सा उपस्थिता जाता। अतः भवतः मनोरथः बहु दूरे नास्ति। अवश्यम् अचिरादेव भवतः मनोरथः नाम पुत्रप्राप्तिरूपः मनोरथः सेत्स्यति सिद्ध्यति इति पुनः वसिष्ठः दिलीपम् उक्तवान्। महोदय, तत्र प्रश्नः अस्ति, श्लोके कीर्तिता इति कथम् आगतः? ए इत्यस्य लोपः। तत्र सन्धिः अस्ति। कीर्तिते एव इति खलु। कीर्तिते एव एचो यवायावः इति एकारस्य स्थाने अयु आदेशः। एकारस्य स्थाने एचो यवायावः इति कीर्तितयु
एव इति कीर्तितयु एव इति जातम्। अनन्तरं यकारस्य भो भगो अघो अपूर्वस्य योषि न तद् नास्ति एतत् लोपो व्योर्वलि न लोपशाकल्यस्य इति अस्ति खलु लोपशाकल्यस्य अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः स्यात् वा अशिपरे इति लोपशाकल्यस्य इति सूत्रेण विकल्पेन यकारस्य लोपः भवति। कीर्तितयु एव इत्यवस्थायां यकारस्य लोपः विकल्पेन भवति अशिपरे। हलिपरे तु हलि सर्वेषाम् इति नित्यं भवति। अतः कीर्तिते एव इत्यवस्थायाम् एचो यवायावः इत्यनेन अयु इति अयादेशः अयु अकारः यकारस्य अयु इति अयादेशः अनन्तरं यकारस्य लोपशाकल्यस्य सूत्रेण विकल्पेन लोपः तदा कीर्तित एव इति जातम्। कीर्तित एव नाम कीर्तिते एव इत्यर्थः। कीर्तितः एव इति पुल्लिङ्गेपि एवमेव भवति कीर्तित एव इत्येव भवति। अतः सन्दर्भानुसारं द्रष्टव्यं कीर्तिते एव इति सन्धिच्छेदः करणीयो वा कीर्तितः एव इति सन्धिच्छेदः करणीयो वा इति सन्दर्भानुसारं द्रष्टव्यम्। अत्र नाम्नि इत्यस्य विशेषणमस्ति नाम्नि इति सप्तम्याम् अस्ति अतः कीर्तिते इति सप्तम्यां करणीयम्। यदि पुल्लिङ्गे विशेष्यं स्यात् तर्हि कीर्तितः किमपि कीर्तितः दिलीपः एवं रूपेण पुल्लिङ्गेपि वक्तुं शक्यते। उभयथापि कीर्तित एव इत्येव भवति। कीर्तिते एव इत्यवस्थायामपि कीर्तित एव कीर्तितः एव स एव इति वदामः खलु तद्वत् अत्रापि कीर्तित एव कीर्तित एव इत्यत्र तत्र भो भगो अघो पूर्वस्य योषि इति रु इत्यस्य स्थाने यकारादेशः अनन्तरं लोपशाकल्यस्य इत्यनेन यकारस्य लोपः। अतः यकारस्य लोपे कृते कीर्तित एव इति जातम्। सन्धि अत्र स्वादिसन्धिः वर्तते। स्वादिसन्धिप्रकरणे इयं प्रक्रिया अस्ति। अस्तु धन्यवादः। नाम भो भगो अघो पूर्वस्य योषि तत्र अतोरोरप्लुतादप्लुते हसि च भो भगो अघो पूर्वस्य योषि हलि सर्वेषाम् इति वर्तते। अत्र तावत् कीर्तिते एव इति अयादेशे लोपशाकल्यस्य इति अकारलोपः तावदेव। अग्रे इदानीं नन्दिनी उपस्थिता वर्तते तर्हि नन्दिन्याः सेवा करणीया वर्तते। सेवा कथं करणीया इति इदानीं सेवायाः प्रकारं तत्र वर्णयति। नाम मनोरथस्य सिद्धिः इच्छा सिद्धिः यदि भवेत् तर्हि नन्दिन्याः सेवा करणीया इति निश्चितमस्ति। तर्हि सेवा कथं करणीया इति वदति वन्यवृत्तिरिमां शश्वतात्मानुगमनेन गां विद्यामभ्यसनेनैव प्रसादयितुमर्हसि। अत्र अर्थान्तरन्यासालङ्कारः विद्यामभ्यसनेन एव उपमालङ्कारः अपि उपमालङ्कारः एव वक्तुं शक्यते। विद्याम् अभ्यसनेन इव विद्यामभ्यसनेनैव नैव इति न विद्यामभ्यसनेनैव उपमालङ्कारः। वन्यवृत्तिः इमां शश्वत् आत्मानुगमनेन गां विद्याम् अभ्यसनेन इव प्रसादयितुम् अर्हसि। वन्यवृत्तिः वन्यवृत्तिः वने भवा वन्या वन्या वृत्तिः यस्य सः वन्यवृत्तिः बहुव्रीहि समासः इकारान्त पुल्लिङ्गः। इमाम् इति इदं शब्दस्य स्त्रीलिङ्गे द्वितीयकवचनं शश्वत् अव्ययम्। आत्मानुगमनेन आत्मनः अनुगमनम् आत्मानुगमनम् इति षष्ठीपुरुष समासः। गां
गो इति ओकारान्त स्त्रीलिङ्गशब्दः उभयलिङ्गशब्दः अत्र स्त्रीलिङ्गे वर्तते गौः गावौ गावः गाम् इति द्वितीयैकवचनं विद्यामिति आकारान्त स्त्रीलिङ्गः द्वितीयैकवचनम् अभ्यसनेन अकारान्त नपुंसकः तृतीयैकवचनम् इव इति अव्ययम् प्रसादयितुम् इति तुमुन्नन्तम् अव्ययम् अर्हसि अर्हपूजायाम् इति धातुः लटि मध्यमपुरुषे एकवचने वर्तते अन्वयः वन्यवृत्तिः इमां गां शश्वत् आत्मानुगमनेन अभ्यसनेन विद्यामिव प्रसादयितुम् अर्हसि। यदा वसिष्ठः दिलीपं कथयति नन्दिन्याः सेवा कथं करणीया इति चेत् त्वं वन्यवृत्तिः भव। प्रथमं वन्यवृत्तिः इत्युक्ते दिलीपस्तु राजा वर्तते, तर्हि प्रासादे सम्यक्तया विशिष्टभोजनादिकं कृत्वा अभ्यासः, परन्तु इदानीं तथा नास्ति। सः व्रती वर्तते, दिलीपः व्रती वर्तते, तर्हि व्रतस्य नियमाः भवन्ति। तत्र एवं रूपेण खाद्यपानादिकं विशिष्टभोजनादिकं कर्तुं न शक्यते। तर्हि कीदृशभोजनम् इत्युक्ते वन्यवृत्तिः। वने विद्यमानाः यथा आहारादिकं स्वीकुर्वन्ति तथा भवतः अपि आहारः, नाम कन्दमूलादिकम् एव भवतः आहारः। वन्यावृत्तिः, अरण्ये जनानाम् आहारव्यवस्था या भवति भवतः अपि तादृशी एव आहारव्यवस्था वर्तते, तथा भवान् भवेत् इति वन्यवृत्तिः इति व्रतस्य एकः नियमः उक्तः। अतः विशिष्ट खाद्यपानादिकं भवता कर्तुं न शक्यते। तादृशः वन्यवृत्तिः भवान् दिलीपः इमां गाम् एतां नन्दिनीं शश्वत् निरन्तरम् आत्मानुगमनेन, आत्मनः पश्चात् गमनेन इत्युक्ते अग्रे गौः गच्छति, फॉलो कुर्वन् नाम तस्य अनुगमनं कुर्वन् भवान् गच्छेत्, तस्य अनुकरणं कुर्वन् अनुसरणं कुर्वन् भवान् गच्छेत्, तथा आत्मनः पश्चात् गमनेन इत्युक्ते नन्दिन्याः फॉलो करणेन इत्यर्थः। नाम अनुकरणम् अनुसरणं कुर्वता भवता प्रसादयितुम् अर्हसि, भवान् प्रसादयितुम् अर्हसि इत्युक्ते सन्तोषयितुं योग्यः वर्तते भवान् इत्यर्थः। कथम् इति चेत् अभ्यसनेन विद्यामिव, अभ्यासकरणेन यथा विद्या सन्तुष्टा भवति, बहु पुस्तकसङ्ग्रहेण विद्या सन्तुष्टा न भवति, अथवा नवरात्रे केवलं सरस्वत्याः पूजनेन अथवा निरन्तरं सरस्वत्याः पूजनेनापि सरस्वती सन्तुष्टा न भवति। सरस्वती कदा सन्तुष्टा भवति? यदा अस्माभिः वारं वारम् अभ्यासः क्रियते, वारं वारं विद्याग्रहणं क्रियते, तदा एव विद्या सन्तुष्टा भवति। अतः अभ्यसनेन, वारं वारम् अभ्यसनेन यथा विद्या सन्तुष्टा भवति तथा नन्दिन्याः अनुकरणेन, निरन्तरम् अनुकरणेन, निरन्तरं तस्य पृष्ठतः गमनेन भवान् तां नन्दिनीं सन्तोषयितुं योग्यः वर्तते। अतः कन्दमूलादिकं खादन् एतां गां निरन्तरं भवान् अनुसरणेन, तस्याः अनुसरणेन तां सन्तोषयितुम् अर्हति, त्वम् अर्हसि इत्यर्थः। यथा विद्याम् अभ्यसनेन, नाम विद्यायाः फॉलो अथवा विद्यायाः अनुकरणं नाम किम्? अभ्यासः। वारं वारम् अभ्यासेनैव विद्या सन्तोषयितुं योग्या वर्तते, सरस्वती सन्तोषयितुं योग्या। तद्वत् भवानपि निरन्तरं तस्याः अनुगमनेनैव तां सन्तोषयितुम् अर्हति इत्यर्थः। महोदय, अत्र वन्यवृत्तिः पुंलिङ्गे अस्ति, परन्तु यदि केवलं वृत्तिः चेत् स्त्रीलिङ्गे, केवलं वृत्तिः स्त्रीलिङ्गे, वन्यावृत्तिः यस्य सः, वन्यावृत्तिः यस्य सः, यस्य परन्तु दिलीपस्य वृत्तिः आहारः वन्यः इत्यर्थः।
वृत्तिः परन्तु इत्युक्ते यदि अत्र आहारः। स्त्री कृते कस्यापि स्त्री न, स्त्री अत्र नास्ति, बहुरी अत्र समासः नास्ति, खलु। परन्तु अस्ति चेत् पदमेकमेव स्त्रीलिङ्गे। वर्तते खलु, हा हा, वन्य। एवमेव वृत्तिः वृत्तिवृत्तयः इति बुद्धिः मतिः इति वा स्त्रीलिङ्गे एव भवति। अस्तु अस्तु। वृत्तिः इत्युक्ते आहारव्यवहारः इत्यर्थः, व्यवहारः। वन्यावृत्तिः इत्युक्ते वन्यः व्यवहारः। वन्यः व्यवहारः कथं भवति इत्युक्ते अरण्ये स्थित्वा विशेषभोगादिकम् अनपेक्ष्य यथा कन्दमूलादिकं खादित्वा तत्र जीवनं यापयन्ति तथा इत्यर्थः। सा एव वन्यावृत्तिः। सा वन्यावृत्तिः कस्य इत्युक्ते दिलीपस्य इदानीम्। अतः यस्य दिलीपस्य वृत्तिः वन्या वर्तते तादृशः वन्यवृत्तिः भवान् त्वम् अर्हसि। वन्यवृत्तिः अर्हसि, वन्यवृत्तिः इति कर्तृपदम्, अर्हसि इति क्रियापदम्। वन्यवृत्तिः त्वम् अर्हसि इति दिलीपः वसिष्ठः कथयति दिलीपम्। अतः वन्यवृत्तिः इति बहुव्रीहिसमासेन पुल्लिङ्गे वर्तते। अस्तु, धन्यवादः। तर्हि तस्याः अनुकरणं कथं करणीयम्? अनुसरणं, नन्दिन्याः अनुसरणम् अथवा सेवा कथं करणीया इति पुनः सेवायाः प्रकारं वर्णयति। प्रस्थितायां प्रतिष्ठेथाः, स्थितायां स्थितिमाचरेः, निषण्णायां निषीदास्यां, पीताम्भसि पिबेरपः। एवं रूपेण नन्दिन्याः सेवा करणीया। प्रस्थितायां प्रतिष्ठेथाः, स्थितायां स्थितिम् आचरेः, निषण्णायां निषीद अस्यां, पीताम्भसि पिबेः अपः। प्रस्थितायां, प्रस्थिता इति आकारान्त स्त्रीलिङ्गः, सप्तमे एकवचनं। प्रतिष्ठेथाः, प्रतिष्ठते, प्र उपसर्गः, स्था धातुः, आत्मनेपदमस्ति, समवप्रविभ्यस्थः इति सूत्रेण। अतः प्रतिष्ठते इत्यस्य लिङि, विधिलिङि मध्यमपुरुषे एकवचने प्रतिष्ठेत, प्रतिष्ठेयातां, प्रतिष्ठेरन्, प्रतिष्ठेथाः, प्रतिष्ठेयाथाम्। एवं रूपेण लङि मध्यमपुरुषे एकवचने भवति। स्थितायाम् इति आकारान्त स्त्रीलिङ्गः, सप्तमे एकवचनं। स्थितिमिति इकारान्त स्त्रीलिङ्गः, द्वितीये एकवचनं। आचरेः, आङ् उपसर्गः, चरगति भक्षणयोः धातुः, विधिलिङि मध्यमपुरुषे एकवचने। आचरेत्, आचरेताम्, आचरेयुः, आचरेः, आचरेतम्। एवं रूपेण निषण्णायाम् आकारान्त स्त्रीलिङ्गः, सप्तमे एकवचनं। निषीद, नि उपसर्गः, षदृ गत्यवसारण इत्यादि धातुना निष्पन्नोऽयं शब्दः, नाम लोट् लकारे मध्यमपुरुषस्य एकवचने। निषीद नाम सीदति। उपनिषद इत्यादिषु यः धातुः वर्तते सद् इति, नाम षदृ गत्यवसारण इति अर्थे विद्यमानः यः षदृ इति धातुः स एव सीद इति आदेशं प्राप्नोति। नि उपसर्गे षत्वं भवति, अतः निषीदति। तस्य लोटि मध्यमपुरुषे एकवचने निषीद, निषीदतं, निषीदत। अस्याम् इति षष्ठे सप्तमे एकवचने इदं शब्दस्य। एवं पीताम्भसि, पीतम् अम्भः यस्याः सा पीताम्भाः, पीताम्भाः, पीताम्भसौ, पीताम्भसः, पीताम्भसि, पीताम्भसोः, पीताम्भस्सु इति बहुव्रीहिसमासः, सप्तमे एकवचनमस्ति, पीताम्भस् इति। यतोहि पीताम्भसि अस्यां नन्दिन्याः विशेषणमस्ति, अतः स्त्रीलिङ्गे। पिबेः, पाने धातुः, लङि लिङि मध्यमपुरुषे एकवचने पिबेत्, पिबेतां, पिबेयुः, पिबेः इति। अपः इति अप् शब्दः, पकारान्त स्त्रीलिङ्गः, नित्यबहुवचनान्तः। आपः, अपः, अद्भिः, अद्भ्यः, अद्भ्यः, अपाम्, अप्सु। एवं रूपेण केवलं बहुवचनान्तमेव भवति। अपः इति द्वितीया बहुवचनमस्ति। अन्वयः एवमस्ति, अस्यां प्रस्थितायां प्रतिष्ठेथाः, अस्यां स्थितायां स्थितिमाचरेः, अस्यां निषण्णायां निषीद, अस्यां पीताम्भसि अपः पिबेः। एवं रूपेण
अनुसरणं नन्दिन्याः अनुसरणम् अनुकरणं कथं कर्तव्यं चेत् एवम् अस्यां प्रस्थितायां यदि नन्दिनी प्रतिष्ठते प्रस्थानं करोति तर्हि भवानपि प्रस्थानं करोतु। यदि नन्दिनी तिष्ठति भवान् अपि तिष्ठतु। यदि नन्दिनी उपविशति भवान् अपि उपविशतु। यदि नन्दिनी जलं पिबति तर्हि भवान् अपि जलं पिबतु। एवं रूपेण तत्र अनुकरणं नन्दिन्याः अनुकरणं कर्तव्यम् इति आशयः। अतः अस्यां प्रस्थितायां नन्दिन्यां प्रचलितायां प्रतिष्ठेताः भवान् अपि प्रचलतु। स्थितायां स्थिरायां स्थितिं स्थिरं स्थिरत्वम् आचरेः आचरणं करोतु। निषण्णायाम् उपविष्टायां निषीद उपविशतु। पीताम्भसी सा जलं पिबति चेत् भवान् अपि जलं पिबतु इत्यर्थः। अपः पिबेः जलं जलपानं करोतु इत्यर्थः। अतः प्रस्थितायां प्रतिष्ठेताः इति आहत्य चत्वारः प्रकाराः अनुकरणस्य उक्ताः। प्रस्थानं, स्थानम्, उपवेशनं, जलपानम् इति तत्र मुख्यतया अनुकरणप्रकाराः चत्वारः। तर्हि सुदक्षिणायाः किं दायित्वं, किं कार्यं, किं कर्तव्यं? दिलीपस्य तु कर्तव्यं निर्दिष्टं। यतोहि वन्यवृत्तिः भूत्वा नन्दिन्याः अनुकरणं करोतु। यतोहि सा तु चरणार्थम् अरण्यं गच्छति प्रतिदिनम्। अतः तस्याः अनुकरणं भवता कर्तव्यं वर्तते। इदानीं तर्हि सुदक्षिणायाः सेवा का, सुदक्षिणायाः दायित्वं किं, कर्तव्यं किम् इति चेत् वदति वधूर्भक्तिमती चैनामर्चितामातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। वधूः भक्तिमती च एनाम् अर्चिताम् आतपोवनात् प्रयता प्रातः अन्वेतु सायं प्रत्युद्व्रजेत् अपि। वधूः ऊकारान्त स्त्रीलिङ्गशब्दः प्रथम एकवचनं, भक्तिमती इति ईकारान्त स्त्रीलिङ्गशब्दः प्रथम एकवचनं, च इति अव्ययम्, एनाम् इति एतत् शब्दस्य द्वितीय एकवचनं स्त्रीलिङ्गे, अर्चिताम् आकारान्त स्त्रीलिङ्गः द्वितीय एकवचनं, आ इति अव्ययम्, तपोवनात् तपोवनम् इति अकारान्त नपुंसकः पंचमे एकवचनं, प्रयता आकारान्त स्त्रीलिङ्गः प्रथम एकवचनं, प्रातर् इति अव्ययम्, अन्वेतु अनुगच्छतु अनुपसर्गः, इण्गतौ एतु इतात् इतां यन्तु इति लोटि मध्य प्रथमपुरुषे एकवचने वर्तते। सायम् इति अव्ययं, प्रत्युद्व्रजेत् प्रति उद् इति उपसर्गद्वयमस्ति, व्रज गतौ इति धातुः, लिङ्लकारे प्रथमपुरुषे एकवचने वर्तते, अपि इति अव्ययम्। भक्तिमती भक्तिः अस्याः अस्ति इति भक्तिमती इति तद्धितान्तशब्दः। आ तपोवनात् इति तत्र पंचमी अस्ति, पंचम्यपाङ्परिभिः इति। अपि परि बहिरञ्चवः पंचम्या, पंचमी अपाङ्परिभिः, तेन पंचमी विभक्तिः आ तपोवनात् इति, नाम तपोवनपर्यन्तम्। अन्वयः एवमस्ति, वधूः भक्तिमती च प्रयता अर्चिताम् एनां प्रातः आतपोवनात् अन्वेतु सायम् अपि प्रत्युद्व्रजेत्। वधूः साध्वी स्नुषा सुदक्षिणा, भक्तिमती नाम भक्तियुक्ता श्रद्धावती भूत्वा, एवं प्रयता इत्युक्ते पवित्रा शुद्धा सती, अर्चितां पूजितां नाम हरिद्रा कुङ्कुमादिकं संस्थाप्य अर्चितां पूजितां एनाम् एतां दिनीं प्रातः प्रातःकाले आतपोवनात् नाम तपोवनपर्यन्तम् अन्वेतु अनुगच्छतु। तपोवन सीमापर्यन्तं नाम आश्रम सीमापर्यन्तं तस्याः अनुकरणं भवति करोतु। नाम तस्याः पूजादिकं विधाय श्रद्धया भक्त्या तस्याः नाम शुद्धा भूत्वा तस्याः पूजां श्रद्धया करोतु। अनन्तरं
तपोवन सीमापर्यन्तम् आश्रम सीमापर्यन्तं तस्याः अनुकरणं करोतु प्रातःकाले गमनसमये प्रस्थानसमये पुनः आगमनसमये सायंकाले आगमनसमये सन्ध्यासमये सायम् अपि सायंकालेपि प्रत्युद्व्रजेत् नाम प्रत्युद्गमनम् इत्युक्ते तस्याः स्वागतं कर्तव्यं कुत्र इत्युक्ते तपोवन सीमा प्रदेशं गत्वा इत्यर्थः। अतः सुदक्षिणायाः दायित्वम् एतावदस्ति। प्रातः नन्दिन्याः अर्चनादिकं कृत्वा श्रद्धया भक्त्या शुद्धा भूत्वा प्रातःकाले तपोवन सीमापर्यन्तं नन्दिनीम् अनुगम्य नन्दिन्याः अनुगमनं कृत्वा अनुसरणं कृत्वा आगन्तव्यं। पुनः सायंकालेपि तपोवन सीमापर्यन्तं गत्वा तस्याः स्वागतं कर्तव्यम् इति तस्य सुदक्षिणायाः तत्र कार्यद्वयं निर्दिष्टमस्ति। अतः सुदक्षिणायाः अधिकदण्डः नास्ति, दोषस्तु दिलीपेन कृतः इति कृत्वा तस्याः पुनः अरण्ये अनुगमनं नास्ति इति ऊहा क्रियते। इदानीं पुनः कियत्पर्यन्तं नन्दिन्याः सेवा करणीया, कति वर्षाणि अथवा कियत्पर्यन्तम् इति अस्ति वा अवधिः, सेवायाः कोऽपि अवधिः अस्ति वा, सेवायाः प्रकारः उक्तः, सुदक्षिणया किं कर्तव्यं दिलीपेन किं कर्तव्यम् इत्यपि उक्तं। तर्हि कियत्पर्यन्तं सेवा करणीया, कति दिनानि सेवा करणीया इति चेत् उच्यते इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम् इति चेत् सीमा सेवायाः सीमा नास्ति। सेवायाः सीमा इत्युक्ते नन्दिन्याः अनुग्रहपर्यन्तम् इत्यर्थः। तदेव वदति इति आप्रसादात् अस्याः त्वं परिचर्यापरः भव अविघ्नम् अस्तु ते स्थेयाः पिता इव धुरि पुत्रिणाम् इति अव्ययम् अव्ययं प्रसादात्, प्रसाद इति अकारान्त पुल्लिङ्गः पंचमे एकवचनम्, अस्याः इति षष्ठे एकवचनं, त्वम् इति त्वं युवा यूयं जानन्ति, परिचर्यापरः परिचर्यायां परः परिचर्यापरः इति सप्तमी तत्पुरुषः अकारान्त पुल्लिङ्गः प्रथम एकवचनं, भव भवतात् भवतं भवत इति भूधातोः लोटि मध्यमपुरुषे एकवचनम्, अविघ्नं विघ्नानाम् अभावः अविघ्नम् इति अव्ययमस्ति, अव्ययभावसमासः अस्ति। अस्तु इति असभूयिधातुः लोट् लकारे अस्तुस्तात् स्तां सन्तु इति प्रथमपुरुषे एकवचनं, ते तव ते इति षष्ठे एकवचनमस्ति। स्थेयाः स्थेयात् स्थेयास्तां स्थेयासुः ष्ठाधातुः आशीर्लिङ्गि मध्यमपुरुषे एकवचने अस्ति। पिता इति ऋकारान्त पुल्लिङ्गः प्रथम एकवचनम्, इव इति अव्ययम्। धुरि धुर् इति रकारान्त स्त्रीलिङ्गः, धूः धुरौ धुरः, धुरि इति सप्तम्याम् एकवचनमस्ति स्त्रीलिङ्गे रकारान्त स्त्रीलिङ्गः। पुत्रिणाम् इति षष्ठी बहुवचनमस्ति, पुत्राः सन्ति तेषाम् इति पुत्रिणः, पुत्री पुत्रिणौ पुत्रिणः इति तद्धितान्त शब्दः। पुत्री पुत्र्यौ पुत्र्यः इति स्त्रीलिङ्गे पुत्री इत्यर्थः। अत्र पुत्री पुत्रिणौ पुत्रिणः नाम पुत्राः सन्ति तेषाम् इति अतयनिठनौ इति तद्धितान्त शब्दः, अतः अत्र पुल्लिङ्गे वर्तते। इदानीम् अन्वयः इति आप्रसादात् त्वम् अस्याः परिचर्यापरः भव ते अविघ्नमस्तु पिता इव पुत्रिणां धुरि स्थेयाः इति वसिष्ठः दिलीपम् आशिषा अनुगृह्णाति। नाम सेवायाः अवधिं सूचयन् आशीर्वादं करोति वसिष्ठः दिलीपं प्रति। इति एवं आप्रसादात् अनुग्रहपर्यन्तं सन्तुष्टिपर्यन्तं नन्दिन्याः सन्तुष्टिपर्यन्तं नन्दिन्याः अनुग्रहपर्यन्तं त्वम् अस्याः
न भवान् अस्याः नन्दिन्याः परिचर्याभरः भव सेवायां तत्परः संलग्नः भवतु अस्तु ते भवतः अविघ्नं नाम अस्यां सेवायां विघ्नाभावः भवतु नाम निर्विघ्नम् अस्तु निर्विघ्नं भवतु भवतः सेवा विघ्नरहिता भवतु इत्यर्थः। एवं पिता इव भवतः पिता अथवा भवतः पूर्वजाः यथा पुत्रिणः आसन् तथैव तेषाम् अग्रे भवान् तिष्ठतु नाम भवानपि पुत्री भवतु नाम पुत्रः नाम सन्तानं भवेत् इत्यर्थः। अतः पिता इव इत्युक्ते भवतः पूर्वजः अथवा पिता यथा भवन्तं प्राप्य पुत्री जातः भवानपि पुत्रं प्राप्य पुत्री भवतु इत्यर्थः इति आशयः। अतः पुत्रवताम् अग्रे भवानपि तिष्ठतु नाम पुत्रवतां धुरि इत्युक्ते पङ्क्तौ पुत्रवतां पङ्क्तौ यथा भवतः पिता आसीत् नाम यथा भवतां परम्परा आसीत् तथैव भवतः अपि अग्रे परम्परा भवतु इति आशयं प्रकटीकुर्वन् अत्र विषयत्रयं वदति। नन्दिन्याः सेवा कियत्पर्यन्तं कर्तव्या इत्युक्ते यावत्पर्यन्तं नन्दिनी सन्तुष्टा भवति तावत्पर्यन्तं सेवा करणीया। पुनः भवतः सेवायां कुत्रापि विघ्नः मास्तु एवम् अग्रे भवान् सफलो भवतु। नाम यथा भवतः पिता भवन्तं प्राप्य पुत्री जातः पुत्रवान् जातः तथैव भवानपि पुत्रं प्राप्य पुत्रवान् भवतु इति आशीर्वादं कृतवान् अस्ति वसिष्ठः। महोदय पुत्री यत् पदमस्ति तत्र स्त्रीलिङ्गे अपि उपयुज्यते। अवश्यं। तो कथं ज्ञातव्यम् अस्ति तत्र स्त्रीलिङ्गे अस्ति वा सन्दर्भानुसारं सन्दर्भानुसारेव अस्तु एवं। तत्र भवतः पुत्री इति चेत् तत्र तनया इत्यर्थः कन्या इत्यर्थः। भवान् पुत्री इति चेत् भवान् सपुत्रः इत्यर्थः। तत्र नकारान्तशब्दपदं नकारान्तशब्दः एव पुत्रिन् इति पुत्रिन् नकारान्तशब्दः। अतः सन्दर्भानुसारम् इदानीं पुत्रश्च पुत्रश्च पुत्रौ पुत्रश्च पुत्री च पुत्रौ मम पुत्रौ स्तः इति चेत् पुनः प्रश्नः भवति पुत्रः पुत्री च पुत्रौ पुत्रश्च पुत्रश्च पुत्रौ ते तत्र स्पष्टतः पुनः प्रष्टव्या भवति। तद्वत् अत्रापि पुत्री इति सन्दर्भानुसारं तत्र पुत्रः अस्य अस्ति इति पुत्री अथवा तनया कन्या इत्यर्थे पुत्री। यदि आशयः अस्ति पुत्री यस्य अस्ति सः कथं पदं भवेत्? सपुत्रीकः इति भवति। सपुत्रीकः सपत्नीकः इतिवत् सपुत्रीकः इति भवति तत्पदं। केवलं पुत्रीकः इति न भवति सपुत्रीकः पुत्र्या सह वर्तते इति सपुत्रीकः। पुत्री अस्य अस्ति इति एवं तत्र अतैनि ठनो इति न भवति यतोहि अतैनि ठनो इति सूत्रं ह्रस्व अकारान्त शब्दः अस्ति चेदेव तत्र इनि प्रत्ययः ठन् प्रत्ययश्च अत्र पुत्री इति ईकारान्त शब्दः खलु अतः पुनः पुत्री अस्य अस्ति इति पुनः ठन् प्रत्ययो वा इनि प्रत्ययो वा न भवति। अतः तदा बहुव्रीः एव वक्तव्यः नाम पुत्री पुत्र्या सह वर्तते अयम् इति यथा सपुत्रः इति उच्यते तद्वत् सपुत्रीकः इति वक्तव्यं भवति। अस्तु एवम् अग्रे इदानीं वसिष्ठस्य आज्ञां स्वीकृतवान् इति वर्णयति। तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रहः आदेशं देशकालज्ञः शिष्यशासितुरानतः। तथा इति प्रतिजग्राह प्रीतिमान् सपरिग्रहः आदेशं देशकालज्ञः शिष्यः शासितुः
आनतः तथा इति प्रतिजग्राह तथा इति अव्ययम् इति इत्यपि अव्ययम् प्रतिजग्राह प्रति उपसर्गः ग्रह उपादाने धातुः लिटि प्रथमपुरुषे एकवचने जग्राह जगृहतुः जगृहुः इति प्रीतिमान् प्रीतिमत् तकारान्त पुल्लिङ्गः प्रीतिः अस्य अस्ति इति तद्धितान्त शब्दः प्रथम एकवचनं सपरिग्रहः परिग्रहेण सह वर्तते इति सपरिग्रहः परिग्रहः इत्युक्ते भार्या इत्यर्थः सपरिग्रहः नाम सपत्नीकः इत्यर्थः बहुरी समासः अकारान्त पुल्लिङ्गः प्रथम एकवचनम् आदेशम् अकारान्त पुल्लिङ्गः द्वितीय एकवचनं देशकालज्ञः अकारान्त पुल्लिङ्गः प्रथम एकवचनं देशश्च कालश्च देशकालौ देशकालौ जानाति इति देशकालज्ञः अत्र उपपद समासः कृदन्त शब्दः शिष्यः अकारान्त पुल्लिङ्गः प्रथम एकवचनं शासितुः शासितृ ऋकारान्त पुल्लिङ्गः षष्ठे एकवचनं आनतः अकारान्त पुल्लिङ्गः प्रथम एकवचनं अन्वयः देशकालज्ञः प्रीतिमान् शिष्यः सपरिग्रहः आनतः शासितुः आदेशं तथा इति प्रतिजग्राह देशकालज्ञः देशं कालञ्च यः जानाति नाम देशः इत्युक्ते स्थानं प्रदेशः पुनः कालः समयः देशं कालञ्च यः जानाति तादृशः दिलीपः एवं प्रीतिमान् हर्षवान् प्रेमवान् यः शिष्यः शासितुं योग्यः अन्तेवासी दिलीपः सपरिग्रहः सुदक्षिणया सहितः पत्न्या सहितः आनतः अत्यन्तं नम्रः विनतः दिलीपः शासितुः आदेष्टुः वसिष्ठस्य नाम आदेशं कुर्वतः वसिष्ठस्य आदेशम् आज्ञां तथा इति प्रतिजग्राह तथैव भवतु तथास्तु इति प्रतिस्वीकृतवान् नाम स्वीकृतवान् इत्यर्थः यः आदेशः वसिष्ठस्य आसीत् तम् आदेशं स्वीकृतवान् अङ्गीकृतवान् इत्यर्थः अतः यः देशकालज्ञः वर्तते यः प्रीतिमान् वर्तते सन्तुष्टः वर्तते यः अन्तेवासी वर्तते यः शासितुं योग्यः वर्तते यः दिलीपः सुदक्षिणया सहितः वर्तते यः अत्यन्तं विनम्रः वर्तते तादृशः दिलीपः अनुशासनं कर्तुः आदेशं कर्तुः वसिष्ठस्य आदेशं तथैव भवतु भवता यथा आदेशः कृतः यथा आदिष्टमस्ति तथैव अहं करोमि इति अङ्गीकृतवान् इति आशयं वर्णितवान् अस्ति। महोदय सपरिग्रहः पदं यत् अस्ति तत्र परिग्रह इत्यस्य तु अन्य अर्थः अपि अस्ति खलु बहवः अर्थाः सन्ति पत्नी परिजनादान मूलशापाः परिग्रहाः इति अमरकोशः शाप इत्यर्थेपि वर्तते परिजनाः इत्यर्थेपि वर्तते पत्नी इत्यर्थेपि अस्ति अमरकोशे अतः अत्र जैनेषु एकः सिद्धान्तः अस्ति अपरिग्रहः इति तत्र तु अर्थः किञ्चित् भिन्नः अस्ति तदेव सत्यम् अपरिग्रहः इत्यत्र स्वीकरण अयोग्यः इत्यपि अर्थेपि वर्तते अपरिग्रहः तदेव अतः भिन्न भिन्न अर्थाः सन्ति अत्र तु परिग्रहः इति पत्नी इत्यर्थः अस्तु इदानीं दिलीपस्य आश्रमं प्रति आगमनादारभ्य समस्यायाः समाधानश्रवणपर्यन्तमपि जातं तर्हि तदा एव उक्तवान् आसीत् सायङ्कालो जातः इति परन्तु निद्रा कृता वा न वा इति भवतां सन्देहः आगच्छति चेत् तस्य सन्देहस्यापि समाधानं करोति तर्हि सायङ्कालः जातः समाधानं प्राप्तं तत्र भोजनं कृतं वा न वा इति मा पृच्छन्तु यतोहि कालिदासः तस्मिन् विषये न उक्तवान् निद्रां कर्तुम् इदानीम् आदिष्टवान् इति वर्णयति
वसिष्ठः निद्रातुम् आदिष्टवान्। यतोहि सेवायाः प्रकारादिकं वर्णितवान् अस्ति। सेवा कथं करणीया, केन कथं करणीया, कियत्पर्यन्तं करणीया इत्यादिकम् उक्तवान्। तर्हि इदानीं रात्रिकालः वर्तते, अतः निद्रां कर्तुम् आदिष्टवान् इति वर्णयति। अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिं सूनुः सूनृतवाक् स्रष्टुः विससर्जोर्जितश्रियम्। अथ अव्ययं प्रदोषे, प्रदोषः इति अकारान्तपुल्लिङ्गः, सप्तमे एकवचनं दोषज्ञः, दोषान् जानाति इति दोषज्ञः उपपदसमासः, अकारान्तपुल्लिङ्गः, कृद्वृत्तिः वर्तते प्रथमे एकवचने। संवेशाय स्यान्निद्राशयनं स्वापः स्वप्नः संवेश इत्यपि इति अमरकोशः। संवेशः इत्युक्ते निद्रा इत्यर्थः। अकारान्तपुल्लिङ्गः चतुर्थे एकवचनं विशां पतिम् इति अत्र समासः अपि वक्तुं शक्यते, पृथक्तया अपि वक्तुं शक्यते। विट् विशौ विशः इति यदि समासः न क्रियते, षष्ठे बहुवचनं समासः क्रियते चेत् विशां पति इति एकमेव पदम्। इकारान्तपुल्लिङ्गः द्वितीय एकवचनं। सूनुः उकारान्तपुल्लिङ्गः आत्मजस्तनयः सूनुः सुतः पुत्रस्त्रियान् त्वमीति अमरः। उकारान्तपुल्लिङ्गः प्रथम एकवचनं। सूनृतवाक्, सूनृतावाक् यस्य सः, सूनृतवाच् चकारान्तपुल्लिङ्गः, अत्र बहुव्रीहि समासः अस्ति। प्रथम एकवचनं पुल्लिङ्गे वर्तते। स्रष्टुः स्रज्, स्रष्टा, स्रष्टा इति स्रष्टृ ऋकारान्तपुल्लिङ्गः, षष्ठे एकवचनं वर्तते। स्रष्टा स्रष्टारौ स्रष्टारः। विससर्ज वि इति उपसर्गः, सृज विसर्गे धातुः। लिटि प्रथम एकवचनं, ससर्ज ससृजतुः ससृजुः इति। ऊर्जितश्रियम्, ऊर्जिता श्रीः यस्य सः, ऊर्जितश्रीः इति पुल्लिङ्गे वर्तते। ऊर्जितश्रियम् इति द्वितीय एकवचनं, ईकारान्तपुल्लिङ्गः। केवलं श्री शब्दः स्त्रीलिङ्गे भवति, अत्र बहुव्रीहि समासः इति कृत्वा पुल्लिङ्गे भवति शब्दः। एवं रूपेण समासः शब्दपरिचयश्च। अन्वयः अथ प्रदोषे दोषज्ञः सूनृतवाक् स्रष्टुः सूनुः ऊर्जितश्रियं विशां पतिं संवेशाय विससर्ज। अथ अनन्तरम्, एवं रूपेण तथास्तु इति आदेशस्वीकारानन्तरं प्रदोषे रात्रौ, रात्रिकाले, दोषज्ञः विद्वान्, विद्वान् विपश्चित् दोषज्ञः इति अमरकोशः अस्ति। अतः दोषज्ञः इत्युक्ते विद्वान् इत्यर्थः। विद्वान् सूनृतवाक् नाम सत्यवादी, स्रष्टुः सूनुः, ब्रह्मणः पुत्रः नाम ब्रह्मणः मानसपुत्रः यः वर्तते वसिष्ठः, सः ऊर्जितश्रियम् अधिकशोभायुक्तम्, ऊर्जिता श्रीः अधिकशोभायुक्तं नाम अत्यन्तं सम्पत्तिसम्पन्नं, विशां पतिं प्रजानां स्वामिनं राजानं दिलीपं संवेशाय निद्रायै निद्रार्थं विससर्ज आज्ञापितवान्, नाम निद्रार्थं त्यक्तवान् इत्यर्थः। निद्रार्थम् आज्ञापितवान् इति तात्पर्यम्। अतः अनन्तरं रात्रिकाले विद्वान् सत्यवादी ब्रह्मणः मानसपुत्रः वसिष्ठः अत्यन्तशोभायुक्तं प्रजापतिं नाम भूपतिं दिलीपं निद्रार्थम् आदिष्टवान्, निद्रार्थं त्यक्तवान्, नाम निद्रां करोतु इति आज्ञापितवान् इति तात्पर्यम्। तर्हि निद्रार्थं का व्यवस्था? यतोहि दिलीपस्तु प्रासादे अंतःपुरे निवसति, तत्र तु सर्वविधव्यवस्था भवति, पर्यङ्कादिकं भवति, परन्तु अत्र कथम्? आश्रमे तु सामान्या व्यवस्था। यद्यपि तपस्वी वर्तते वसिष्ठः, तपोबलेन सः सर्वविधव्यवस्थां कर्तुं समर्थः, तथापि सः जानाति
दिलीपः इदानीं व्रती वर्तते, अतः व्रतस्य ये नियमाः सन्ति तत्र रागभोगादयः त्यक्तव्याः, अतः एकाग्रतया व्रतमाचरणीयमिति हेतोः सः कुशशय्यां व्यवस्थापयति इति वर्णयति। सत्यामपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास वन्यामेवास्य संविधाम्। सत्याम् अपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास वन्याम् एव अस्य संविधाम्। सत्याम् अपि सती सत्यौ सत्यः इति सप्तमी एकवचनम् ईकारान्तस्त्रीलिङ्गः अपि इति अव्ययम्। तपःसिद्धौ तपसः सिद्धिः तपःसिद्धिः तस्याम् इति षष्ठी तत्पुरुषसमासः इकारान्तस्त्रीलिङ्गः सप्तमी एकवचनम्। नियमस्य अपेक्षा नियमापेक्षा तया इति षष्ठी तत्पुरुषसमासः आकारान्तस्त्रीलिङ्गः तृतीय एकवचनम्। मुनिः इति इकारान्तपुल्लिङ्गः प्रथम एकवचनम्। कल्पवित् कल्पं वेत्ति इति कल्पवित् उपपदसमासः दकारान्तपुल्लिङ्गः प्रथम एकवचनम्। कल्पयामास कल्पयति कृपुसामर्थ्ये इति धातुः निजन्तः लिटि कल्पयामास कल्पयामासतुः कल्पयामासुः इति प्रथम एकवचनमस्ति प्रथमपुरुषस्य। वन्याम् आकारान्तस्त्रीलिङ्गः द्वितीय एकवचनम्। एव इति अव्ययम्। अस्य इदं शब्दस्य षष्ठे एकवचनं पुल्लिङ्गे। संविधाम् आकारान्तस्त्रीलिङ्गः द्वितीय एकवचनम्। अन्वयः एवमस्ति। कल्पवित् मुनिः तपःसिद्धौ सत्याम् अपि नियमापेक्षया अस्य वन्यामेव संविधां कल्पयामास। कल्पवित् कल्पः इत्युक्ते व्रतं शास्त्रं, नाम एतादृश व्रतादिकं यद् कथयति तदेव कल्पशास्त्रं भवति। अतः कल्पं जानानः, कल्पवित् इत्युक्ते व्रतनियमं जानानः सः मुनिः वसिष्ठः तपःसिद्धौ सत्यामपि तपश्चर्यायाः निष्पत्तौ विद्यमानायां सत्यामपि, नाम तपःसिद्धिः अस्ति चेदपि नियमापेक्षया, नाम नियमस्य व्रताचरणस्य विधिम् अवलोक्य अस्य दिलीपस्य कृते वन्यामेव अरण्ये निष्पादितां वने भवामेव, नाम वने विद्यमान सामग्र्या निर्मितामेव निश्चयेन संविधाम् इत्युक्ते शय्यासामग्रीं, नाम कुशादर्भादिना कुशादिना कुशकाष्ठादिना निर्मितामेव शय्यासामग्रीम् इत्युक्ते खट्वां पर्यङ्कं कल्पयामास कल्पितवान् व्यवस्थापितवान्। अतः प्रासादे यथा मञ्चादिकं भवति तथा नास्ति, अत्र कुशासनं नाम वने प्राप्तवस्तुना निर्मिता शय्या वर्तते, तादृशशय्यामेव सः कल्पितवान् दिलीपस्य कृते इति। वस्तुतः तपःसिद्धिः वर्तते, तपोबलेन सः पर्यङ्कव्यवस्थामेव कारयितुं शक्नोति महर्षिः वसिष्ठः, तथापि सः कल्पविद् वर्तते, नाम नियमं जानाति, व्रताचरणे कीदृशः व्यवहारः भवेत्, कीदृशी व्यवस्था भवेत्, कीदृशम् आचरणं भवेत् इति सः जानाति इति कृत्वा वन्यामेव संविधां कल्पयामास। संविधा इत्युक्ते संविधीयते अनया इति संविधा सामग्री, नाम शय्यासामग्री इत्यर्थः। नाम निद्रार्थं यद्यत् साधनम् अपेक्षते, कुशादि निर्मितः यः पर्यङ्कः तादृशमेव सः कल्पितवान् इत्यर्थः। अतः तपःसिद्धिः अस्ति चेदपि सः राजभोगादि प्रासादे या निद्राव्यवस्था कल्प्यते तां न कल्पितवान्, यतः सः कल्पवित् मुनिः कल्पविद् वर्तते। अतः अस्मिन् प्रसङ्गे व्रतस्य आचरणं दिलीपः कुर्वन् अस्ति, तर्हि तदनुसारमेव तदनुयोग्यमेव तत्र निद्रा व्यवस्थापनं भवेत् इति हेतोः सः वन्यामेव शय्यासामग्रीम् उपकल्पितवान् इति आशयः।
अवगतं खलु? सर्वे शृण्वन्तः सन्ति खलु? आं महोदय। अथवा शय्यासामग्री इति श्रुतं निद्रा आगता वा? ओके। इदानीं अयं श्लोकः अस्य सर्गस्य अन्तिमः वर्तते। एतावत्पर्यन्तम् अनुष्टुप् छन्दस्य एव श्लोकाः जाताः। इदानीं प्रहर्षिणी छन्दसि श्लोकः अस्ति। म्नौज्रौगस्त्रिदशयतिः प्रहर्षिणीयम् इति तत्र लक्षणमस्ति। मगणः नगणः एवं जगणः रगणश्च म्नौज्रौगस्त्रिदशयतिः प्रहर्षिणीयम् इति तत्र प्रहर्षिणी वृत्तस्य लक्षणम्। अतः अयं श्लोकः प्रहर्षिणी वृत्ते वर्तते, अन्तिमश्लोकः। इदानीं व्रताचरणस्य शुभोदयः भवति, व्रतपरिपालनस्य शुभोदयः। अतः निद्रां कर्तुम् आदिष्टवान्, शय्यायाः कल्पनामपि उपस्थापनमपि कृतवान् इति पूर्वश्लोके वर्णितम्। इदानीं प्रातःकालोऽपि जातः। अतः कथं नाम कस्मिन् समये इदानीम् उत्थानम् इति चेत् ब्राह्ममुहूर्ते इति आशयं वर्णयति। नो चेत् तस्य पुनः निद्रा आगता वा न वा इत्यादि विचारः कालिदासेन न कृतः। यतोहि प्रासादात् तत्र आश्रमं गतवान्, तत्र मशकादिकम् आसीत् वा, निद्रा आगता वा न वा इत्यादि अपि बहवः विचाराः भवेयुः। तेषां प्रश्नानाम् अत्र समाधानं नास्ति। इदानीं ब्राह्ममुहूर्ते उत्थानम्, अतः 9 तु उत्थानमिति नास्ति। निर्दिष्टां कुलपतिना सपर्णशालाम् अध्यास्य प्रयतपरिग्रहद्वितीयः तच्छिष्याध्ययननिवेदितावसानां संविष्टः कुशशयने निशां निनाय। निर्दिष्टां कुलपतिना सह पर्णशालाम् अध्यास्य प्रयतपरिग्रहद्वितीयः तच्छिष्याध्ययननिवेदितावसानां संविष्टः कुशशयने निशां निनाय। निर्दिष्टाम् आकारान्तस्त्रीलिङ्गः, द्वितीयैकवचनमस्ति। कुलपतिना, कुलपति इति इकारान्तपुल्लिङ्गः। तृतीयैकवचनं कुलस्य पतिः कुलपतिः तेन इत्यर्थः। षष्ठीतत्पुरुषसमासः। सः इति जानन्ति पर्णशालां, पर्णानां शाला पर्णशाला कुटीरं। षष्ठीतत्पुरुषसमासः आकारान्तस्त्रीलिङ्गः द्वितीयैकवचनम्। अध्यास्य अधिउपसर्गः आस उपवेशने इति धातुः ल्यबन्तमव्ययम्। प्रयतपरिग्रहद्वितीयः आकारान्तपुल्लिङ्गः प्रथमैकवचनं। परिग्रहः एव द्वितीयः, द्वितीया सहधर्मिणी इति उच्यते। द्वितीया, मम द्वितीया इत्युक्ते मम अहं प्रथमः, द्वितीया इत्युक्ते सेकेंड सा एव। पुनः मम द्वितीयः इत्युक्ते द्वितीया सहधर्मिणी इत्युक्ते द्वितीयपत्नी इति नास्ति। द्वितीया इत्युक्ते अहं प्रथमः सा द्वितीया इति, अतः द्वितीया इति उच्यते पत्न्याः कृते द्वितीया। अतः द्वितीयः इति परिग्रहः, परिग्रहः इति पुल्लिङ्गे अस्ति, अतः परिग्रहः द्वितीयः। नाम परिग्रहः सहायः, प्रयतः, प्रयतः परिग्रहः एव द्वितीयः यस्य सः, प्रयतपरिग्रहः द्वितीयः इति बहुव्रीहिसमासः अस्ति। अकारान्तपुल्लिङ्गः प्रथमैकवचनं। तच्छिष्याध्ययननिवेदितावसानां, तस्य शिष्याः, तस्य नाम वसिष्ठस्य शिष्याः, तच्छिष्याः, तच्छिष्याणाम् अध्ययनं, तच्छिष्याध्ययनं, तच्छिष्याध्ययनेन निवेदितम् अवसानं यस्याः सा, तच्छिष्याध्ययन निवेदितावसाना। रात्रिः इत्यर्थः, निशा इत्यर्थः। बहुव्रीहिसमासः आकारान्तस्त्रीलिङ्गः द्वितीयैकवचनं। संविष्टः इति अकारान्तपुल्लिङ्गः, निद्रितः इत्यर्थः, निद्राणः प्रथमैकवचनं। कुशशयने, कुशस्य शयनं कुशशयनं। षष्ठीतत्पुरुषसमासः।
सप्तम एकवचनमस्ति अकारान्त नपुंसकः। निशामिति आकारान्त स्त्रीलिङ्गः द्वितीय एकवचनमस्ति। निनाय नीन् प्रापणे धातुः लिटि प्रथमपुरुषे एकवचनं। निनाय निन्यतुः निन्युः इति भवति। एवं रूपेण शब्दपरिचयः। अन्वयः एवमस्ति। प्रयतपरिग्रहद्वितीयः सः कुलपतिना निर्दिष्टां पर्णशालाम् अध्यास्य कुशशयने सम्मिष्टः तच्छिष्याध्ययननिवेदितावसानां निशां निनाय। प्रयतपरिग्रहद्वितीयः धर्मपत्नी सहायकः नाम पवित्र शुद्ध पत्नी द्वितीयः सहायकः नाम पत्नी एव सहायकरूपेण यस्य वर्तते तादृशः दिलीपः कुलपतिना वंशगुरुणा वसिष्ठेन निर्दिष्टां सूचितां पर्णशालां कुटीरम् अध्यास्य अधिष्ठाय प्राप्य कुशशयने दर्भशय्यायां सम्मिष्टः सुप्तः निद्रां कृतः तच्छिष्याध्ययननिवेदितावसानां वसिष्ठस्य शिष्याणां पठनेन वेदाध्ययनेन मंत्रोच्चारणेन सूचितां समाप्तां निशां रात्रिं निनाय यापितवान् नाम निद्रा समाप्ता इत्यर्थः। सः वसिष्ठः दिलीपस्य कृते पर्णशालायां यद् कुशशयनं शयनार्थं व्यवस्थापितवान् आसीत् तत्र सः निद्रां कृतवान्। पत्नी सहितः सः दिलीपः निद्रां कृतवान्। अनन्तरं प्रातःकाले कदा उत्थितवान् इति चेत् वसिष्ठस्य शिष्याः प्रातःकाले वेदाध्ययनं कुर्वन्ति स्म नाम ब्राह्ममुहूर्ते उत्थाय ते मन्त्रोच्चारणं कुर्वन्ति स्म। तेषां मन्त्रोच्चारणं श्रुत्वा सः प्रातःकालः जातः इति पत्नी सहितः उत्थितवान् इति तात्पर्यम्। अतः एवं रूपेण सः रात्रिं यापितवान् नाम रात्रिः समाप्ता प्रातःकालः जातः इति तात्पर्यम्। तर्हि इतः परं तत्र नन्दिन्याः सेवा अग्रिमसर्गात् साक्षात् आरभ्यते। एतावत्पर्यन्तं नन्दिन्याः सेवायाः आरम्भः सेवारम्भः प्रथमसर्गे उक्तः। सेवा तावत् द्वितीयसर्गे वक्ष्यते इति। एतावत्पर्यन्तं रघुवंशस्य सामान्यपरिचयादारभ्य दिलीपस्य नन्दिनी सेवारम्भपर्यन्तं वयं प्रथमसर्गे पठितवन्तः। के विचाराः आगताः स्मरन्ति वा आदितः आरभ्य अथवा अग्रे अग्रे वयं पठितवन्तः पूर्वं स्मृतं वा? यदधीतं तद् गुरवे समर्पितम् इति भवत् स्मरन्ति वा? अथवा अद्य संख्या किञ्चित् वर्धते अन्तिमकक्षा इति। अस्तु कदा आरभ्य इति चेत् वागर्थायो इति मङ्गलश्लोकादारभ्य कालिदासस्य ग्रन्थरचना सामर्थ्य विषयमारभ्य रघुवंशस्य राज्ञां सामान्यपरिचयमारभ्य मनोः प्रथमराजत्वेन आरभ्य अनन्तरं दिलीपस्य वर्णनम् आरभ्य एतावत्पर्यन्तं मुख्यविषयाः वर्णिताः। तत्र केचन अल्पाः विषयाः केचन दीर्घाः विषयाः। दिलीपः यदा आगतवान् यदा नायकः आगतः तदा तत्र चलनचित्रम् आरब्धम्। तावत्पर्यन्तं पृष्ठभूमिः आसीत्। दिलीपस्य वर्णनादारभ्य मुख्यविषयाः। दिलीपस्य वर्णनमित्यपि तत्र मुख्यविषयः। अनन्तरं
पुनः सन्तानावरोधे कारणं ज्ञातुं वसिष्ठस्य आश्रमं प्रति प्रस्थानसमये मार्गे अनुभूताः अनुभवाः, अनन्तरं वसिष्ठस्य आश्रमः कीदृशः, वसिष्ठस्य तत्र ये मुनयः सन्ति, तत्र मृगाः सन्ति, नाम आश्रमस्य वातावरणं कीदृशमासीत् इति मुख्यविषयः। अनन्तरं नाम राज्ये सर्वं कुशलमस्ति, कुशलप्रश्नविचारः। राज्ये सर्वं कुशलमस्ति तर्हि का आपत्तिः इति कापि आपत्तिर्नास्ति अन्या इति दिलीपस्य कथनानन्तरं यदर्थम् आगतवान् आश्रमं प्राप्तवान् दिलीपः तत् कारणं निवेदयति, सन्तानावरोधः इति। तत्र निमेषमात्रेण सः एकाग्रचित्तेन अवलोक्य सः सन्तानावरोधकारणमपि वदति। तत्र पुनः निवेदनमपि वर्णितं, नाम सन्तानस्य अभावे कीदृशं दुःखं भवति, कीदृशं कष्टं भवति इत्यपि स्वकीयं कष्टमपि सः तत्र निवेदितवान्। अनन्तरं तत् कष्टं विज्ञाय दिलीपः सन्तानावरोधकारणे सुरभेः तिरस्कारः इति वदन् तत्र किञ्चित् वर्णनं कृतं, किमर्थं सः शापः न श्रुतः इत्यादि। ततः समाधानं किं, परिहारः, तिरस्कारस्य परिहारः कः इति परिहारोऽपि सूचितः। नन्दिनी सेवा इत्येव परिहारः। सेवा प्रकारः कीदृशः इति प्रकारः अपि आदौ कैश्चित् श्लोकैः उक्तः। एते विषयाः प्रथमसर्गे कालिदासेन वर्णिताः। तत्र मुख्यविषयाः ये सन्ति, नाम आरम्भे अस्माभिः दिलीपस्य वर्णनम् एवं रघुवंशस्य सामान्यपरिचयः इति यद् वर्तते, तत्रैव दीर्घाङ्कप्रश्नाः भवन्ति। तत्र गतवर्षस्य प्रश्नपत्रप्रारूपमपि प्रेषितमिति मन्ये, नो चेत् पुनः प्रेषयामि। तथा प्रश्नाः भवन्ति। पुनः एकं दत्तकार्यम् असैन्मेण्ट् भवद्भिः लेखनीयं भवति। एकस्मिन् पत्रे एकम्, अस्मिन् पत्रे कस्मिन्नपि विषये एकं दत्तकार्यम् असैन्मेण्ट् लेखनीयं भवति। पत्रत्रयमस्ति तर्हि असैन्मेण्ट् त्रयं लेखनीयमस्ति। तत्र केचन विषयाः पूर्वं दत्ताः परि अन्यत्र कक्षायां, ते एव विषयाः रघुवंशे भवन्ति। तान् विषयानपि अहं चिन्तयामि। अन्यथा तद्विहाय स्वकीयम् अभीष्टं विषयमपि स्वीकृत्य भवन्तः लेखितुमर्हन्ति। तत्र निर्बन्धः नास्ति, बहु लेखनीयं नास्ति, स्वकीयशैल्या स्वकीयभाषया एव, नाम संस्कृतभाषया लेखनीयं। 5 to 10 पेजेस्, 5 पृष्ठतः 10 पृष्ठपर्यन्तम् अधिकाधिकम् एकम् असैन्मेण्ट् लेखनीयं भवति। कस्मिन्नपि विषये, अस्मिन् पत्रे विषयत्रयमस्ति, व्याकरणभागः अस्ति, पुनः साहित्यभागे द्वयमस्ति, त्रयमस्ति। अतः कस्मिन्नपि विषये शक्यते एकम् असैन्मेण्ट्। पुनः व्याकरणमपि अस्माभिः पठितं खलु? आं महोदय। तदपि स्मर्तव्यम्। अतः अग्रे अग्रे वयं पठितवन्तः, तर्हि पूर्वं किं पठितं वा न वा, पाठितं वा न वा इत्यपि पुनः सन्देहः भवति। अतः एकवारं पुनः स्मारणं कुर्वन्तु, येन
इतोपि ज्ञानस्य वर्धनं स्मरणं च भवति। महोदय असैन्मेण्ट् निमित्तं विषयाः दीयन्ते वा भवता? नाम किञ्चित् मार्गदर्शनार्थं निदर्शनार्थं केचन विषयाः दीयन्ते। ते एव इति नास्ति, न सन्ति, अन्येपि विषयाः भवितुम् अर्हन्ति। उदाहरणार्थं केचन विषयाः मया दीयन्ते, तान् अतिरिच्य अन्येपि विषयाः स्वीकर्तुं शक्यन्ते। Mahodaya, we can write in English or Sanskrit or Hindi, isn't it? Exam. Assignment? Assignment अपि तथैव भवतु, चिन्ता नास्ति। Can we write assignment in Sanskrit and exam in English? परन्तु गूगल बाबा आश्रयं न करणीयम्। डायरेक्ट सर्च कृत्वा कॉपी पेस्ट एकस्मिन् निमेषे असाइनमेंट समाप्तं इति न करणीयं। प्लेगरिजम चेक करोमि। अतः स्वकीय शैल्या स्वकीय बुद्ध्या लेखनीयमस्ति। नाम हिन्द्यां वा संस्कृतेन वा अथवा आङ्ग्लभाषया वा स्वकीय ज्ञानं तत्र भवेत्। स्वकीय ज्ञानस्य प्रकाशनं तत्र भवेत्। पञ्चपृष्ठान्येव, बहूनि न सन्ति, पञ्चपृष्ठानि। केवलं पृष्ठपूरणमपि न चिन्तनीयम्। पृष्ठपूरणमिति कथा अस्ति खलु, केनचित् पृष्ठं अश्वस्य विषये लिखन्तु इति, 10 पृष्ठानि। सः किं लिखितवान्? अश्वः टक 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 इति 10 पृष्ठानि लिखितवान्। अन्तिमपृष्ठे एवं शब्दं करोति इति उदाहरणार्थम् एवमेव उक्तवान्। अतः स्वकीय ज्ञानं तत्र किञ्चित् प्रकाशितं भवेत्, यद् ज्ञातं। ओके, यदि परीक्षा कदा भवितुं शक्यते? अगस्ट् मासे अन्ते, मासान्ते चलति वा? अगस्ट् मासे, जुलै मासः इदानीं चलति, आरम्भः। पत्रद्वयं तु समाप्तं खलु, इदानीम् अत्रैव किञ्चित् अवशिष्टमस्ति, तदपि अस्मिन् मासे समाप्यते। अन्यः कश्चित् लघुभागः अस्ति, कथाभागः। ओके, इतोपि किमपि प्रष्टव्यमस्ति? महोदय, प्रश्नपत्रस्य रूपरेखा दत्ता आसीत् वा? पाठ्यक्रमे आसीत् किञ्चित्, परन्तु सैम्पल् पेपर् अपि अस्ति, तत् प्रेषयामि। परन्तु एषः तु प्रथमवारं भवति खलु एषः पाठ्यक्रमः? सत्यं सत्यं। तर्हि प्रायः पूर्वतनं नास्ति, केवलं रघुवंशविषये अस्ति। रघुवंशस्य पूर्वं सर्टिफिकेट् प्रोग्राम् इत्यादिकं जातमस्ति, अतः रघुवंशस्य वर्तते। सर्वं मिलित्वा पत्रं नास्ति, तद् करणीयमस्ति। नाम अत्र व्याकरणस्य कश्चन भागः, काव्यभागे भागत्रयमस्ति, ततः अपि द्वयं एवं रूपेण विभज्य आगच्छति सर्वत्र। अतः एकं पठामश्चेत् उत्तीर्णता भवति इति न, सर्वं पठनीयं, सर्वस्मात् प्रश्नः आयाति। अतः सर्वभागः अपि स्मर्तव्यः। Can you provide guidance for other papers also? For Raghuvansham, you have spoken now. For other papers also, how we should go about, what points we should write? एकं सैम्पल् क्वश्चन् पेपर् प्रेषयामि। व्याकरणेपि इदानीं
सन्धिः अस्ति सन्धिः इदानीं शुद्ध्युपास्यः इति अस्ति अत्र सूत्रसहितं कथं सन्धिः भवति इति लेखनीयं सुधी उपास्यः इति स्थिते ईकारस्य स्थाने यकारः आदेशः भवति इको यणचि इति सूत्रेण तस्य सूत्रस्य कः अर्थः तस्य सूत्रस्य अर्थः लेखनीयः अप्लिकेशन् करणीयं सूत्र सन्धि विषये काव्ये तु एवं कर्णभारं नाटकमस्ति तत्रापि श्लोकः आयाति तत्रापि कश्चन युद्धसन्दर्भः एवं रूपेण कश्चन सन्दर्भः आयाति तादृशसन्दर्भः लेखनीयः रघुवंशेऽपि वर्णनं वर्तते मुख्यवर्णनम् अतः कथाभागः ज्ञातव्यः तथा दीर्घप्रश्नाः एवं तत्र डीप्लि बहु गभीरतया किमपि नागच्छति यतोहि भागत्रयमस्ति इति बहु तत्र डीप्लि बहु गभीरतया प्रश्नाः न पृच्छन्ते सामान्यप्रश्नाः एव भवन्ति Mahodaya, for language and literature paper assignment, we have Karnabhara and Raghuvamsha and also Dashak Kumara Charita. So in the 5 to 10 pages, should we include all the three or we should choose one and write? एकमेव For assignment. एकस्मिन् पत्रे एकमेव लेखनीयं तत्र व्याकरणं भवितुमर्हति कर्णभारं भवितुमर्हति रघुवंशं भवितुमर्हति दशकुमारचरितं भवितुमर्हति एकमेव मिलित्वा नास्ति एकमेव So we have one assignment for each paper. We should submit three assignments. Total 3 assignments. Dhanyawad. Total. Each paper 1 assignment. तत्र उपविषयाः बहु भवितुम् इदानीं लैंग्वेज लिटरेचर तत्र विषये चतुष्टयम् अस्ति असाइनमेंट एकमेव your choice. Does it mean 10 pages for each assignment or 10 pages? Each assignment. Maximum 10 pages, not minimum. एकस्य पत्रस्य 1 assignment. एकं दत्तकार्यम्. एकस्य दत्तकार्यस्य minimum 5 pages, maximum 10 pages. A4 size. A4 size एव. पुनः नोटबुक मध्ये पेज भवति तदपि एवं भवति. नो चेत् प्रिंट आउट एतावत् भवति मैप तदपि नास्ति. A4 size पेपर. तत्र बैक टू फ्रंट बैक लेखितुं शक्यते. बैक टू बैक. Should we provide a hard copy? Should we send a hard copy? No. Only digital. Digital India. PDFs. PDF. You can send PDF only. PDF file. Mahodaya, once again about this literature, kathas, we should just to do some, I don't know, I didn't get it. There will be some questions or what will be there? Or we are just swasya padaihi vivaranam dattum. Kim? Satyam. Tathaiva. स्वकीय भाषया स्वकीय शैल्या इत्यर्थः. नाम कुत्रचित् पुस्तके अथवा वेबसाइट मध्ये विद्यमानमेव न स्वीकरणीयम् इति तात्पर्यम्. स्वकीय यथा सहायं स्वीकर्तुं शक्यते. सर्वमपि पठित्वा स्वकीय बुद्ध्या आलोच्य लेखनं तावत्. इत्युक्ते तत्र रघुवंशं सम्पूर्णं पठित्वा सम्पूर्णं पठित्वा इदानीं दिलीपस्य वर्णनविषये अस्ति
इदानीं पश्यन्तु रघुवंशे तत्र कर्तव्यविचाराः, रघुवंशे सामाजिकविचाराः एवं रूपेण स्वीकर्तुं शक्यन्ते ओवराल् समष्टिरूपेण। नो चेत् दिलीपस्य तत्र रघुवंशस्य प्रथमसर्गे आश्रमवर्णनं स्वीकृत्य प्रथमसर्गे शापवृत्तान्तः इति स्वीकृत्य एवं रूपेण विषयं स्वीकृत्य असैन्मेण्ट् लिखितुं शक्नुवन्ति। परन्तु तत्र 10 पेजेस् भवितुं न अर्हति। 10 एकस्य श्लोकस्य 10 पेजेस् भवितुम् अर्हति। भवती यदा लिखन्ति भवती पश्यतु, एकस्य श्लोकस्य 1 घण्टा व्याख्यानं भवति तर्हि एकस्य श्लोकस्य 10 पेजेस् अपि भवितुम् अर्हति। भवती यथा एङ्गल्स् भवती भिन्न दृष्ट्या यथा चिन्तनं करोति तथा विषयः लभ्यते। इदानीं दिलीपस्य वर्णनं 10 श्लोकास्, तर्हि अभवत् खलु एकस्य श्लोकस्य 1 पृष्ठं चेदपि 10 श्लोकानां 10 भवन्ति। तदेव न लेखनीं, किञ्चित् विचिन्त्य एकैकस्य शब्दस्य किञ्चित् विश्लेषणम् एनालिसिस् करणीयं, किञ्चित् विश्लेषणं कर्तव्यम्। Like analysis, you mean like overall literature, how it goes, who is Dilip or... शक्यते एवं। बहु रघुवंशे तु बहु साहित्यं लभ्यते, तत् दृष्ट्वा स्वयं चिन्तनम् आयाति। अधिकं नास्ति, यदा लेखनम् आरभ्यते झटिति तत्र 5 पृष्ठानि कथं गतानि इत्येव न ज्ञायते। यदा एकवारम् आरम्भं कुर्वन्ति चेत् अतः बहु क्लेशः नास्ति, 5 पृष्ठानि इति एवं समाप्यन्ते। In grammar also, we can choose vibhaktis or sandhi as option. So I can write about sandhis for 5 to 10 pages or vibhaktis of explaining about vibhaktis. Different. And what about the main manuscript? भिन्न उदाहरणानि स्वीकरणीयानि। तदेव उदाहरणं न सुद्वीपास्य इत्येव नास्ति, अन्यत् इति अपि इत्यपि एतादृश उदाहरणं। श्लोकेषु भिन्न भिन्न उदाहरणानि लभ्यन्ते, तादृश उदाहरणानि स्वीकृत्य एक्स्प्लेन् करणीयं, तर्हि नवीनं भवति किञ्चित्। What about the other papers? Manuscriptology paper. So we can choose any of the topics taught to us and write about 5 to 10 pages. About the materials or types of manuscripts. Yes. And can we quote from other sources also? Any quotations? Related to this paper. Topics only. Related to this, but outside the syllabus, outside whatever from sources. No problem. Will be there some... will be there some... Avadatu Bhagini. Will be there some topics like provided, like to choose maybe 2-3 topics and we can choose, or any topics? Any topic. What is the deadline? 25th to 30th bhavati va? 25th to 30th bhavati va? Examination mode. Exam va etavata nishchayah nasti. University. 25th to 30th like university examinations duties santi mahoday. Atah kinchit kleshah eva. 27 to 30 va? 25th to 30th mahoday. Oh, August. No, July. July nasti. July 25th August. to July मध्ये परीक्षा न सन्ति। August मध्ये August एव। अस्तु महोदय, तदा चिन्ता। जुलै मध्ये न सन्ति, जुलै मध्ये न सन्ति, August मासे। August मासेपि आफ्टर् 15। क्लेशः नास्ति। किञ्चित् तदेव विरामम्। एकः संशयः अपि मया पृष्टमस्ति किल महोदय गणे।
एकत्र एवमेव दत्तमस्ति सुखे प्लस अनिच्छा इति कथं भवति इति तद् पूर्वरूपसन्धिः सुखे एव वा भवति सुखे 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 हा प्लस हा अनिच्छा अनिच्छा एकः अनन्तरं ह्रस्वकारः एव आगच्छति किल तद् यान्तावान्तदेशसन्धिमध्ये एव दत्तमस्ति अतः एव मम सम्भ्रमः भवति हा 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 सुखे अनिच्छा इति यान्तवान्तादेशसन्धिः न एङः पदान्तादति इति पूर्वरूपं भवति सुखे इति पूर्वरूपं एङः पदान्तादति इति सूत्रं पदान्तादेङः अतिपरे पूर्वरूपम् एकादेशस्य एङः पदान्तादति इति सूत्रम् एचो यवायावः इति यान्तवान्तादेशः कुत्र भवति ह्रस्व आकारे परे अपदान्तविषये इदानीं सुखे खलु हरे ए इति अस्ति हरे ए हरये इति तस्य उदाहरणं सुखे अनिच्छा सुखे अ इति ह्रस्वाकारः अग्रे अस्ति सुखे इति पृथक् पदम् अनिच्छा इति पृथक् पदमस्ति अतः एङः पदान्तादति इति तत्र स्पेशल् सूत्रम् एचो यवायवः इति किञ्चित् कामन् अचि परे इति उच्यते तत्र एचो यवायवः इत्यत्र एचः क्रमात् ऐ औ आयाव् एते स्युः अचि अचि एतत्तु अति अति इत्युक्ते केवलं ह्रस्वाकारे परे एव अतः एतद् विशिष्टं सूत्रं भवति पूर्वरूपविधायकम् एङः पदान्तादति सूत्रम् अतः यद् स्पेशल् भवति यद् विशिष्टं भवति तदेव प्रथमम् अतः सुखे अनिच्छा सुखे अनिच्छा इत्येव भवति तत्र अवग्रहचिह्नम् वा अवग्रहः लेखितुं शक्यते अथवा न लेखितुं शक्यते तत्र निर्बन्धः नास्ति तत्तु पाणिनीयव्याकरणे तथा अनिवार्यता नास्ति तत् केवलं शाकटायनव्याकरणे तत् लिख्यते अनिवार्यतया अन्यत्र पाणिनीयव्याकरणे अनिवार्यता नास्ति केवलम् अकारः अस्ति अथवा आसीत् इति दर्शयितुम् अवग्रहः एस् इति लिख्यते तावत् तत् योजयित्वा लिखामश्चेदपि पर्याप्तम् एस् लिखामश्चेत् झटिति ज्ञायते अत्र आकारः अस्ति अथवा सुखे अनिच्छा इति वयं सन्धिच्छेदं कुर्मः सुलभतया अनिवार्यता नास्ति महोदय तत्र वदतु Yeah, just 2 points. When is the last date for submission of assignments? The deadline? Deadline 20 July. 20 July. 20 July deadline. पुनः यदि इतोपि अपेक्षते डेड्लैन् किञ्चित् 21 एवं किञ्चित् चिन्ता नास्ति And डेड्लैन् उपरि अपि पुनः डेड्लैन् कदाचित् अपेक्षते खलु by 20 July. 20 July इति स्थापयन्तु यदि किञ्चित् न जातम् एकं दिनं ततः चिन्ता नास्ति The next one is should this be handwritten or can we type it? Should I handwrite? द्वयमपि चलति द्वयं नो प्राब्लम् द्वयमपि उभयमपि handwritten चेदपि समीचीनं टाइपिंग चेदपि समीचीनं तत् उभयमपि अस्माभिः दृश्यते नाम कथम् इति अवलोकयामः Yeah, because if it is handwritten, we have to scan it and send it, or in the PDF, we can PDF. type it. Document typed. Okay. And will you give the link where we should send? हाँ, मेल नंबर मेल आईडी अहं दास्यामि अनन्तरं मेल आईडी मध्ये प्रेषणीयम् धन्यवादः केवलं मेल आईडी मेल मध्ये एव डोंट सेंड ऑन व्हाट्सएप व्हाट्सएप इति तद् वेस्ट अवकरः तत्र असाइनमेंट चेत् पुनः आगतं वा न वा किमपि न ज्ञायते अतः केवलं मेल मध्ये एव प्रेषणीयं मेल संख्याम् अहम् अनन्तरं गणे प्रेषयामि महोदय तत्र गूगल ड्राइव स्थापितम् अस्ति तत्र प्रायः लिपिविषये सर्वाणि गृहकार्याणि तत्र समर्पितानि सन्ति तत्रैव समर्पयामः गूगल ड्राइव कृतम् अस्ति तत्र यदि असाइनमेंट निमित्तं वा आमाम्
कस्य असैन्मेण्ट् निमित्तं कृतमस्ति? सायन्त महोदयस्य। परन्तु तत्र सर्वेषां द्रष्टुं शक्यते, अहम् अन्येषामपि द्रष्टुं शक्नोमि, तर्हि प्रायः मेल् द्वारा अपि एव। मेल् द्वारा योग्यं, कान्फिडेन्शियल् भवति इति। अस्तु अस्तु, इंटर्नल खलु। आमां। ओके, अस्तु तर्हि मिलामः। धन्यवादः महोदय। ओके, थैंक यू। मिलामः पुनः। धन्यवादः। धन्यवादः।